विशिष्यते ज्ञेयस नित्य सन्नासी येन दृष्टि न कांक्षते निर्द्वन्द्व हि महाबाहो सुखं बध्नात् प्रमुच्यते सांख्ययोगै पृथक् बाला प्रबद्धन्ते न पण्डिताः एकमपि अस्तितः सम्यक् उभयर्विन्दते फलम् यत्सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च य पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्त मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्त विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वाण्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तमन्यते तत्त्ववित् पश्यन् शृण्वन् विश्वन् जिघ्रन् अस्नन् गच्छन् सपन् शशन् अलपन् विसृजन् गृह्णन् उष्मिन्नन् शमिनोति